वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगेन्द्रमथास्य शिष्यम् श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यं तं तोटकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अपार करुणा सिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखर गुरुं प्रणमामि मुदान्वहम्। यत्कृपालेशमात्रेण पुमान् पूर्णः प्रजायते तं वन्दे ब्रह्मविद्धुर्यं सद्गुरुं चन्द्रशेखरम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। मौनौ व्याख्या प्रकटितपरब्रह्मतत्त्वं युवानम् वर्षिष्ठान्तेव सदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। मौनं व्याख्या व्याख्या प्रकटित परब्रह्मतत्त्वं युवानम् वसिष्ठान्तेव वसिष्ठान्तेव सदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। वटविटपि समीपे भूमिभागे निषण्णम् सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि।
वटविटपि समीपे भूमिभागे भूमिभागे निषण्णम् निषण्णम् सकलमुनिजनानां ज्ञानदातारमारा ज्ञानदातारमारात् त्रिभुवनगुरुमीशं त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं दक्षिणामूर्तिदेवम् जननमरणदुःखच्छेददक्षं जननमरणदुःखच्छेददक्षं नमामि। नमामि। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तुच्छिन्न संशयाः। चित्रं वटतरोर्मूले वृद्धा वृद्धाश्या शिष्या गुरुर्युवा गुरुर्युवा गुरोस्तु गुरोस्तु मौनं मौनं व्याख्यानं व्याख्यानं शिष्यास्तु शिष्यास्तु छिन्न छिन्न संशयाः। संशयाः। निधये सर्वविद्यानां विषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। निधये सर्वविद्यानां सर्वविद्यानां विषजे विषजे भवरोगिणां भवरोगिणां गुरवे गुरवे सर्वलोकानां सर्वलोकानां दक्षिणामूर्तये दक्षिणामूर्तये नमः। नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय प्रणवार्थाय शुद्धज्ञानैकमूर्तये शुद्धज्ञानैकमूर्तये निर्मलाय निर्मलाय प्रशान्ताय प्रशान्ताय दक्षिणामूर्तये दक्षिणामूर्तये नमः। नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ईश्वरो ईश्वरो गुरुरात्मेति गुरुरात्मेति मूर्तिभेदविभागिने मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये दक्षिणामूर्तये नमः। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया भगिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। विश्वं विश्वं दर्पणदृश्यमाननगरी दर्पणदृश्यमाननगरी तुल्यं तुल्यं निजान्तर्गतं निजान्तर्गतम् पश्यन्नात्मनि मायया पश्यन्नात्मनिमायया यथा बहिरिवोद्भूतं यथा निद्रया निद्रया यः यः साक्षात् साक्षात् कुरुते कुरुते प्रबोधसमये प्रबोधसमये स्वात्मानमेवाद्वयम् स्वात्मानमेवाद्वयम् तस्मै तस्मै श्रीगुरुमूर्तये श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। श्रीदक्षिणामूर्तये। तत्त्वसुधा नाम व्याख्यायाः पठनं कुर्वन्तः स्म। तत्र ततः प्रतीच्येव जगत्प्रपञ्चोऽध्यस्तः अनुभूयते। जगत्प्रपञ्चः अध्यस्तः अनुभूयते भ्रान्त्या बहिः एव इति भावः इति एतत् वाक्यपर्यन्तं गतवर्गे दृष्टवन्तः। इदानीं ननु इति आरभ्य पठामः। ननु इति अत्र
प्रश्नः पृच्छ्यते टीका व्याख्याकारेण एव प्रश्नः पृष्ट्वा तस्य उत्तरमपि ददाति। प्रश्नोत्तरैः एतावत् प्रश्नोत्तरैः किं लभ्यते, किं प्राप्यते इति चेत् संशयरहितज्ञानं लभ्यते। अतः एव ग्रन्थकारः भाष्यकारः अपि स्वयमेव पूर्वपक्षीदृष्ट्या प्रश्नं कृत्वा तस्य उत्तरमपि ददाति। तेन सम्यक् ज्ञानं, संशयरहितज्ञानं, तदेव मननम् इति। मननम् इत्युक्ते किम्? मननात् पूर्वं श्रवणं, श्रवणकाले यत् श्रुतं तस्य मनसि यदा ग्रहणं कुर्मः तत्र प्रश्नः उदेति, बहवः प्रश्नः तत्र सम्भवन्ति। श्रवणकाले अपि प्रश्नं प्रष्टुं शक्यते अथवा मननकाले। यदि प्रश्नः नास्ति तथा ग्रन्थकारः भाष्यकारः अपि भाष्ये अस्माभिः दृष्टं स्वयमेव प्रश्नं कृत्वा तस्य उत्तरमपि ददाति। तेन ज्ञानं संशयरहितज्ञानं भवति। तदर्थमेव पूर्वपक्षी अथवा विद्यार्थी शिष्यः कोऽपि भवतु, सः प्रश्नः पृच्छति। पूर्वपक्षी वा अथवा विद्यार्थी, पूर्वपक्षीरूपेण अथवा विद्यार्थी शिष्यरूपेण वा कोऽपि भवतु, प्रश्नः पृच्छ्यते। इदानीं ननु इति आरभ्य पठनीयं। ननु ननु स्वात्मनि प्रपञ्चः स्वात्मनि प्रपञ्चः अध्यस्तः चेत् बाध्येत। अध्यस्तः चेत् बाध्येत। प्रपञ्चोऽध्यस्तश्चेत् बाध्येत। अत्र अवग्रहः न दृश्यते। सन्धिविच्छेदं कृत्वा प्रपञ्चः अध्यस्तः चेत् बाध्येत। न च कदाचिदपि न च कदाचिदपि बोधः अनुभूयते। बोधः अनुभूयते। अतः अतः न आत्मनि अध्यस्तः न आत्मनि अध्यस्तः किन्तु बहिः बहिः परमार्थतः एव परमार्थतः एव स विद्यते इति आशङ्क्य स विद्यते इति आशङ्क्य यथा स्वप्नप्रपञ्चः यथा स्वप्नप्रपञ्चः अध्यस्तः अपि अध्यस्तः अपि तदा सत्यः इव भाति। तदा सत्यः इव भाति। प्रबोधसमये बाध्यते प्रबोधसमये बाध्यते। तथा एव अयमपि तथा एव अयम् अपि जगत्प्रपञ्चः जाग्रत्प्रपञ्चः क्षम्यताम् जाग्रत्प्रपञ्चः तत्त्वज्ञानात् पूर्वं सत्यत्वेन भातः भातः अपि आचार्येण परमदयालुना साक्षात् परमेश्वर अवताररूपेण उपदिष्ट तत्त्वमस्यादि महावाक्य
उपदिष्ट तत्त्वमस्यादि महावाक्य महावाक्यजन्य प्रत्यक ब्रह्मैक्य साक्षात्कार समये महावाक्यजन्य प्रत्यग ब्रह्मैक्य साक्षात्कार समये समूलं बाधितः सन् समूलं बाधितः सन् प्रत्यक अभिन्न अद्वितीय प्रत्यक अभिन्न अद्वितीय ब्रह्ममात्रतया ब्रह्ममात्रतया परिशिष्यते इति अभिप्रेत्य आह परिशिष्यते इति अभिप्रेत्य आह यः साक्षात् इत्यादिना यः साक्षात् इत्यादिना ननु इति इति आशंका अथवा आशंका इत्युक्ते डौट् आशंका ननु अथवा पूर्वपक्षिणः प्रश्नः ऑब्जेक्शन ननु स्वात्मनि प्रपञ्चः अध्यस्तः चेत् बाध्येत न च कदाचिदपि बोधः अनुभूयते ब्रह्म सत्यं जगन्मिथ्या तदेव अद्वैत सिद्धान्तः यदा अद्वैत सिद्धान्तम् अङ्गीकुर्मः ब्रह्म सत्यं जगन्मिथ्या इति तत्र जगत् आत्मनि अध्यस्तं भवति इति उच्यते प्रपञ्चः अध्यस्तः कुत्र स्वात्मनि आत्मनि तद् तन्मतं पूर्वपक्षी तन्मतं दूषयितुं पूर्वपक्षी अतः तर्कयति अत्र शङ्काकर्ता सः भवतु शिष्यः अथवा पूर्वपक्षी सः यदि पूर्वपक्षिः तर्हि पूर्वपक्षी खण्डनं करोति ब्रह्म सत्यं जगन्मिथ्या इति अस्माकं सिद्धान्तस्य खण्डनं करोति शिष्यः चेत् प्रश्नः पृच्छति ब्रह्म सत्यं जगन्मिथ्या कथं वदति ननु इति पदेन ननु इति शब्दः शङ्कायाः आरम्भे प्रयुज्यते ननु इत्युक्ते किन्तु परन्तु इति अर्थः किन्तु स्वात्मनि स्वीय आत्मनि प्रपञ्चः अध्यस्तः नामरूपात्मकमिदं विश्वं जगत् अध्यस्तः आरोपितः कल्पितः कल्पितः चेत् यदि कल्पितः तर्हि बाध्येत तस्य बाधः भवेत् तस्य कल्पित जगतः बाधः भवति अतः सः निवर्तेत किन्तु नैव कदाचिदपि बोधः अनुभूयते किन्तु नैव कदाचिदपि कस्मिन्नपि काले बोधः न अनुभूयते बोधः इति अधिष्ठानज्ञानं बोधः ब्रह्म साक्षात्कारः न अनुभूयते यत्र अध्यासः भवति तत्र अधिष्ठान ज्ञानेन तस्य बाधः
भवति तदेव लोके अनुभूयते। यदा यदा रज्जौ आरोपित सर्पः असर्पभूतायां रज्जौ सर्प आरोपणम् अध्यारोपः। यदा रज्जु यदा सर्पः रज्जौ अध्यस्थः आरोपितः तत्र रज्जौ सर्पस्य अध्यासः भवति। किन्तु दीपेन रज्जुज्ञाने सति यदा रज्जुज्ञानं भवति तत्र सर्पस्य बाधः भवति। दीपम् आनयित्वा अन्धकारे रज्जुः न दृश्यते। रज्जौ सर्पस्य आरोपः अध्यासः भवति। दीपप्रकाशनेन यदा रज्जुज्ञानं भवति रज्जुज्ञाने सति सर्पस्य बाधः भवति। सः न तु सर्पः किन्तु रज्जुः इति अधिष्ठान ज्ञानं भवति। तदेव बोधः। किन्तु बोधः कदापि अधिष्ठान ब्रह्मणः बोधः कदापि न अनुभूयते अस्माभिः। शुक्तो रजतस्य अध्यासः रज्जौ सर्पस्य अध्यासः। इयं शुक्तिः इति यदा सम्यक् ज्ञानं भवति अयं रज्जुः इति यदा सम्यक् ज्ञानं जायते तत्र रजतं नास्ति इति बाधः भवति। सर्पः नास्ति इति बाधः भवति। तर्हि तथा एव यदि अद्वैतीनां मते जगत् आत्मनि अध्यस्थं भवति तर्हि रज्जुसर्पवत् शुक्तिका रजतवत् अस्य जगतः अपि बाधः भवेत्। अस्य जगतः अपि बाधः भवति भवेत्। अतः अत्र शंका क्रियते यत् वयं सर्वदा जगत् पश्यामः एव सत्यत्वेन एव पश्यामः। जगतः बाधः न भवति। जगत् सत्यत्वेन अस्माकं जगत् सत्यत्वेन अस्माकं दृष्टिगोचरं भवति। जागृत स्वप्न सुषुप्तिषु अपि जगत् आत्यन्तिक बाधः न अनुभूयते अस्माभिः। अहं ब्रह्मास्मि जगत्कारणं ब्रह्म अहमस्मि इति अनुभवः कस्यापि यदा बाधः भवति कस्यापि साधारणजनस्य न जायते। यदि जगत् अध्यस्थं भवति तर्हि तस्य निवृत्तिः बाधः दृश्येत। किन्तु जगत् तु यथा यथा प्रतीयते पूर्वं तस्य बाधः न कोऽपि पश्यति। अतः जगत् अध्यस्थं नास्ति। जगत् सत्यम् एव अस्ति इति पूर्वपक्षिणः अभिप्रायः। अतः सः वदति अध्यस्थः प्रपञ्चः स्वात्मनि अध्यस्थः प्रपञ्चः बाध्येत। अध्यस्थः चेत् बाध्येत। किन्तु जगत् सत्यत्व इव एव भाति सर्वदा। यथा पूर्वं तथा एव पश्चादपि बाधः न भवति न दृश्यते केनापि। अतः जगत् सत्यं न मिथ्या। अस्माकं दृष्टान्तः ब्रह्म सत्यं जगन् मिथ्या। पूर्वपक्षी वदति जगत् सत्यम्। अतः अस्य उत्तरस्य प्रश्नः अस्माकमपि एषः प्रश्नः मनसि उदेति। किम् उत्तरम्? अद्वैत सिद्धान्ते अस्य उत्तरम् एतावत्
क्रियते जगत् प्रातिभासिकं नास्ति किन्तु व्यावहारिकम्। अतः यावत् पर्यन्तं बाधः न भवति तावत् तावत् पर्यन्तं न बाधः न भवति यावत् पर्यन्तं तत्त्वमसि इति महावाक्यैः अपरोक्षज्ञानं न जायते। अपरोक्षज्ञानं न जायते। तत्त्वमस्यादिवाक्यैः यावत् अपरोक्षज्ञानं न भवति तावत् जगतः बाधः न भवति। ज्ञानिनः दृष्ट्या एव जगतः बाधः भवति। बाधितवृत्त्या प्रतीतिः। अज्ञानिनां कृते जगत् सत्यवत् एव भासते। अतः ज्ञानिनां कृते ब्रह्मसत्यं जगन्मिथ्या, अज्ञानिनां कृते जगत् सत्यवत् भासते। अत्र पूर्वपक्षी अतः न आत्मनि अध्यस्तः किन्तु बहिः परमार्थतः एव, बहिः इत्युक्ते बहिः बाह्यप्रपञ्चः परमार्थतः एव विद्यते इति आशङ्क्य यदा प्रश्नः करोति तस्य उत्तरम् एतावत् अस्माभिः दत्तमस्ति। अत्र पूर्वपक्षी वदति अहं ब्रह्म एव अस्मि, अहं ब्रह्मैवास्मि जगत् नास्ति इति बोधः न जायते। अतः जगत् आत्मनि अध्यस्तं नास्ति। यदि इदं जगत् आत्मनि अध्यस्तः तर्हि जगतः बाधः भवति। किन्तु अहं ब्रह्म एव अस्मि जगत् नास्ति इति बोधः न जायते। अतः जगत् आत्मनि अध्यस्तं नास्ति। जगत् तु आत्मनः बहिः स्वतन्त्रतया सत्यत्वेन सत्यं जगत् सत्यं भवति, विद्यते, स्वतन्त्रतया विद्यते इति पूर्वपक्षिणः शङ्का, पूर्वपक्षिणः वादः। अस्य उत्तरम् आचार्य अस्मिन् श्लोके दक्षिणामूर्ति प्रथमश्लोके आचार्यः स्वप्नदृष्टान्तेन वदति। यथा स्वप्नप्रपञ्चः अध्यस्तः अपि यथा स्वप्ने वयं पश्यामः गृहाणि, पर्वतान्, शत्रून्, नद्यः, सर्वान् वयं पश्यामः स्वप्नप्रपञ्चे। ते च तस्मिन् काले स्वप्नकाले एव सत्याः इव भासते। स्वप्नप्रपञ्चः अध्यस्तोऽपि तदा सत्यः इव भाति। कुत्र? स्वप्नकाले सत्यः इव भासते। कोऽपि स्वप्ने न चिन्तयति इदं सर्वं मृषा मिथ्या इति, स्वप्नकाले न चिन्तयति। किन्तु यदा एव कश्चित् तं बोधयति अथवा सः स्वयं प्रबुद्धः भवति प्रबोधसमये, तदा एव स्वप्नप्रपञ्चः बाध्यते, नश्यति, समूलं नश्यति। यदा स्वप्नात् उत्तिष्ठः भवति तदा एव प्रबोधसमये एव स्वप्नप्रपञ्चः नश्यति। तावत्पर्यन्तं स्वप्नजगत् सत्यवत् भाति, सत्यः इव भासते। ता एव अयं प्रपञ्चः अपि, जाग्रत् प्रपञ्चः अपि।
तथैव अयमपि जागृतप्रपञ्चः अविद्यायाः कार्यम् तत्त्वज्ञानात् पूर्वम् इति युक्ते तत्त्वज्ञानात् पूर्वम् अज्ञानमेव अतः अविद्यायाः कार्यमेव अयं जागृत प्रपञ्चः अयं जागृत तत्त्वज्ञानात् पूर्वकम् आत्मसाक्षात्कारात् पूर्वकम् अयं जागृत प्रपञ्चः सत्यत्वेन भाति सत्यत्वेन प्रतीति सत्यत्वेन भातः अपि आचार्येण परमदयालुना आचार्येण गुरुणा गुरुः परमदयालुः दयालुः परमकृपालुः साक्षात् परमेश्वर अवतारः अस्ति गुरुः आचार्यः गुरुः न केवल मनुष्यः अपि तु साक्षात् परमेश्वरस्य अवतारः यदा सः तत्त्वमसि इति महावाक्यस्य उपदेशं करोति तदा एव अन्तःकरणे साक्षात्कारः जायते ब्रह्म साक्षात्कारः उपदिष्ट तत्त्वमस्यादि वाक्यजन्य प्रत्यक् ब्रह्मैक्य साक्षात्कार समये साक्षात् परमेश्वर अवतार रूपेण गुरुः परमेश्वरः एव परमश्च असौ ईश्वरः परमेश्वरः परमेश्वरस्य अवतारः गुरुः सः एव रूपं यस्य सः अवतरति शिष्यानां कृते अवतरति उपदिशति उपदिष्टैः तत्त्वमसि इत्यादि महावाक्यैः उत्पन्नैः जीवात्म परमात्मा एकत्व अनुभवस्य काले उपदिष्ट तत्त्वमस्यादि महावाक्य जन्य प्रत्यक् ब्रह्मैक्य साक्षात्कार समये साक्षात्कारः तत् त्वम् असि इति इत्यादि आदिपदात् शास्त्रेषु बहूनि महावाक्यानि सन्ति तत्त्वमस्यादि इत्युक्ते तत् त्वम् असि इति आदि येषां तानि वाक्यानि तत्त्वमस्यादि वाक्येभ्यः जन्यः किं ज्ञानं किं तत् ज्ञानम् ऐक्यज्ञानं तयोः ऐक्यं प्रत्यक् ब्रह्म ऐक्यं तदेव साक्षात्कारः भवति तस्मिन् काले प्रबोधकाले साक्षात्कार समये यदा भवति ब्रह्म साक्षात्कारः ऐक्य ब्रह्म प्रत्यक् ब्रह्म ऐक्य साक्षात्कारः तदा समूलं बाधितः भवति अज्ञाननाशः समूलं बाधितः अज्ञानस्य नाशः भवति अज्ञानसहितं विनष्टः सन् प्रत्यक् अद्वितीय ब्रह्ममात्रतया प्रत्यगात्मना न भिन्नः अभिन्नः प्रत्यगात्मना अभिन्नः यः अद्वितीय ब्रह्म मात्रतया अद्वितीयम् इत्युक्ते न द्वितीयं यस्मिन् तत् अथवा यस्य अद्वितीयं किं तत् ब्रह्म अद्वितीयं तत् ब्रह्म अद्वितीयं ब्रह्म तस्य भावः अद्वितीय मात्रता तया परिशिष्यते अवशिष्टः भवति अद्वितीयं ब्रह्म एव अवशिष्यति अज्ञाननाशनेन तत्त्वमस्यादि उपदिष्ट महावाक्यैः यदा ऐक्यज्ञानं जायते तदा अध्यासः समूलम् अज्ञानसहितं यदा बाधितः जगति या सत्यत्वबुद्धिः भवति सा नश्यति अज्ञानेन सह समूलं बाधितः सन् प्रत्यक् अभिन्न अद्वितीय ब्रह्म मात्रतया तदेव अवशिष्यते ब्रह्म एव प्रत्यक् अभिन्न ब्रह्म
अद्वितीय ब्रह्म एव अवशिष्टः भवति इति अभिप्रेत्य भगवान् आचार्यः शंकराचार्यः आह यस् साक्षात् प्रबोध समये इत्यादिना यस् साक्षात् इत्यादिना इति यस् साक्षात् प्रबोध समये स्वात्मानमेवाद्वयम् इति यस् साक्षात्कारात् साक्षात् इत्यादिना अभिप्रेत्य आह कः आह आचार्यः शंकराचार्यः कुत्र श्लोके दक्षिणामूर्ति श्लोके आह आह इति यदा साक्षात्कारः भवति तदा दृश्यमानम् इदं जगत् सत्यत्वेन दृश्यमानम् इदं जगत् मिथ्या मिथ्या इति ज्ञानं साक्षात्कार समये ज्ञानिनः कृते भवति अतः उक्तं यस् साक्षात् इत्यादिना यदा अयं साक्षात्कारः भवति तदा जगत् समूलं बाधितं भवति समूलम् इत्युक्ते अज्ञानेन सह इदं जगत् अध्यस्तः आत्मनि जगत् प्रतीयते अज्ञानेन अतः जगत् ब्रह्मणि आत्मनि अध्यस्तं भवति अतः सत्यवत् भाति तस्य कारणम् अज्ञानम् अतः समूलम् इत्युक्ते अज्ञानेन सह बाधितः जगत् बाधितं भवति यथा अंधकारस्य निवृत्तौ तज्जन्य भ्रमः सर्पः नश्यति तथा एव अविद्या निवृत्तौ जगत् नश्यति इत्युक्ते जगति या सत्यत्व बुद्धिः अस्ति सा नश्यति अन्ते किम् अवशिष्यते केवलं प्रत्येकभिन्न अद्वितीय ब्रह्म एव इत्युक्ते मम स्वरूपं ब्रह्म एव अवशिष्यते ब्रह्मणः भिन्नं किमपि वस्तु नास्ति तद् ब्रह्म अहमेव मत्तः भिन्नः किमपि नास्ति इति ज्ञानं तदेव अत्र अत्र तत्त्वसुधा व्याख्याकारेण उक्तम् इदानीं द्वितीयपरिच्छेदः यः अध्यस्त प्रपंच अधिष्ठानभूतः अध्यस्त प्रपंच अधिष्ठानभूतः प्रत्यगात्मा प्रबोधसमये गुरूपदिष्टमहावाक्यात् गुरुणा उपदिष्टं यत् महावाक्यं तस्मात् ज्ञानोत्पत्तिकाले अद्वयम् सर्वप्रपञ्चस्य समूलस्य बाधितत्वेन व्यदादिद्वयरहितं स्वात्मानं एव व्यदादि अधिष्ठानभूत ब्रह्म अभिन्नं सच्चिदानन्दात्मकम् प्रत्यंशम् एव साक्षात् कुरुते सच्चिदानन्दात्मकम्
सच्चिदानन्दात्मकम् ब्रह्म अहम् अस्मि इति ब्रह्म ब्रह्म अहम् अस्मि इति अप्रतिबन्धेन अप्रतिबन्धेन अव्यवधानम् अनुभवति। अव्यवधानम् अनुभवति। यत्र तु अस्य यत्र तु अस्य सर्वम् आत्मा एव अभूत् सर्वम् आत्मा एव अभूत् तत् केन कं पश्येत् तत् केन कं पश्येत् इत्यादि श्रुतेः इत्यादि श्रुतेः तस्मै उक्तरूपाय तस्मै उक्तरूपाय श्रीगुरुमूर्तये श्रीगुरुमूर्तये श्रीगुरुः साक्षात्कृत ब्रह्म तत्त्वतया श्रीगुरुः साक्षात्कृत ब्रह्म तत्त्वतया त्रिविध परिच्छेदशून्यः त्रिविध परिच्छेद शून्यः ज्ञानोपदेष्टा पुरुषः ज्ञानोपदेष्टा पुरुषः तन्मूर्तये तन्मूर्तये तद्रूपेण अवस्थिताय तद्रूपेण अवस्थिताय श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये दक्षिणा दिक् अभिमुखा दक्षिणदिक् अभिमुखा दक्षिणाभिमुखा मूर्तिः विग्रहः मूर्तिः विग्रहः यस्य तस्मै तस्मै यः अध्यस्त प्रपञ्चः अधिष्ठानभूतः प्रत्यगात्मा यथा रज्जौ सर्पस्य आरोपः भवति चुक्तिकायां रजतस्य आरोपः तथा एव आत्मनि अस्य प्रपञ्चस्य अध्यासः भवति। अतः अधिष्ठानं किम् आत्मा एव अधिष्ठानम् अस्ति। प्रपञ्चः अध्यस्तः अध्यस्तप्रपञ्चः अधिष्ठानभूतः प्रत्यगात्मा प्रपञ्चः अध्यस्तः अध्यस्तः इत्युक्ते अधिष्ठानं भवति एव। किम् अधिष्ठानम् अधिष्ठानं प्रत्यगात्मा अधिष्ठानः ब्रह्म अधिष्ठानम् अध्यस्त प्रपंच अधिष्ठान भूतः अध्यस्त कल्पितस्य अध्यस्त इत्युक्ते कल्पितस्य जगतः यः आधार रूपः अस्ति अध्यस्त प्रपंचाधिष्ठान भूतः अध्यस्तः च असौ प्रपंचः अध्यस्त प्रपंचः कर्मधारय अध्यस्त प्रपंचस्य अधिष्ठानम् अध्यस्त प्रपंचाधिष्ठानम् अध्यस्त प्रपंचाधिष्ठानं भूतः रूपः प्राप्तः अध्यस्त प्रपंचाधिष्ठान भूतः कः सः प्रत्यगात्मा वियदादि अधिष्ठान भूत ब्रह्म अभिन्नम् अत्र उक्तं वियदादि अधिष्ठान भूत ब्रह्म अभिन्नम् वियत् इत्युक्ते आकाशः आकाशादि प्रपञ्चस्य आधारभूतेन अधिष्ठानभूतेन किं वर्तते ब्रह्म ब्रह्मणा सह ब्रह्म अभिन्नं ब्रह्मणा सह एकीभूतम् अतः वियदादि द्वयरहितम् आकाशादि द्वैत प्रपंच शून्यम्
वेदादिः इत्युक्ते वियत आदिः येषां तानि वेदादीनि वियत इति पुंसकलिङ्ग वेदादीनां द्वयं वेदादिद्वयं वेदादिद्वयेन रहितं वेदादिद्वयेन द्वैतप्रपञ्चेन रहितं यः यः इति उक्तं यः श्लोके अपि अस्ति यः साक्षात् प्रबोधसमये यः इत्युक्ते कः अधिकारी पुरुषः मुमुक्षुः यः अध्यस्थ प्रपञ्च अधिष्ठान भूतः प्रत्यगात्मा तत् वेदादिद्वयरहितम् वेदादिद्वयरहितम् इति इत्युक्ते द्वैतरहितम् अद्वयम् द्वितीयवस्तुरहितम् एकमेव द्वितीयम् वेदादि अधिष्ठानभूत ब्रह्म अभिन्नम् इति सर्वप्रपञ्चस्य समस्त जगतः समूलस्य अविद्यासहितस्य बाधितत्वेन बाधितः कथं बाधितः मिथ्यात्मनिश्चयेन मिथ्यात्मनिश्चयः एव बाधितः बाधितत्वेन इत्युक्ते मिथ्यात्मनिश्चयेन तस्य निवृत्तिः भवति जगतः निवृत्तिः भवति स्वात्मानमेव निजस्वरूपम् आत्मानं स्वात्मानमेव अन्तरात्मानमेव प्रत्यञ्चम् अन्तरात्मानं प्रत्यगात्मा साक्षात् कुरुते प्रत्यक्षतया अनुभवति कदा ज्ञानकाले अनुभवति साक्षात् कुरुते प्रबोधसमये ज्ञानकाले अध्यस्तस्य बाधः भवति तत्र तस्मिन् काले केवलम् अधिष्ठानम् एव अवशिष्यते अधिष्ठानं ब्रह्म एव अतः प्रबोधसमये ज्ञान उत्पन्नकाले ज्ञानोदयकाले इत्युक्ते अविद्या निद्रायाः निवृत्तिकाले यदा विद्या नश्यति ज्ञानमेव अवशिष्यते तस्मिन् काले ज्ञानोत्पत्तिकाले ब्रह्मात्मैक्यबोधस्य उत्पत्तौ सत्यां ज्ञानोत्पत्तिकाले इति सप्तमी सत्यां प्रतिसप्तमी ब्रह्मात्मैक्यबोधस्य उत्पत्तौ सत्यां तत्र किं भवति अध्यस्तस्य जगतः बाधः भवति अधिष्ठानं ब्रह्म एव अवशिष्यते तद्ब्रह्म अहमस्मि इति तत्त्वमस्यादि वाक्यैः गुरुणा उपदिष्ट तत्त्वमस्यादि वाक्यैः अहम् आत्मा ब्रह्म ब्रह्मणः अभिन्नम् इति अद्वयं ब्रह्म साक्षात् कुरुते सच्चिदानन्दात्मकम् अहं ब्रह्म सच्चिदानन्दात्मकं प्रत्यञ्चम् एव ब्रह्म अभिन्नं साक्षात् कुरुते सच्चिदानन्दात्मकं ब्रह्म अहमस्मि इति आत्मज्ञानं स्वतः न भवति अतः एव उक्तं गुरूपदिष्ट महावाक्य तत्त्वमस्यादि वाक्यैः तदर्थमेव आचार्यः शङ्कराचार्यः उक्तं महावाक्य तत्त्वमस्यादि गुरु उपदिष्ट शास्त्र उपदेशात् महावाक्य उपदेशात् एव भवति अतः एव गुरु उपदिष्ट महावाक्यात् गुरुणा उपदिष्टेभ्यः तत्त्वमसि इत्यादि महावाक्यैः जन्यज्ञानेन गुरुणा उपदिष्टं गुरुणा किमुपदिष्टं शास्त्रमेव महावाक्यमेव तत्त्वमस्यादि इत्यादि वाक्यानां विचारेण यदा अन्तःकरणे अहं ब्रह्मास्मि इति वृत्तिः उदेति तदा अविद्यायाः नाशः भवति अविद्यायाः नाशः आत्म साक्षात्कारः आत्मसाक्षात्कारः इत्युक्ते तत्तु न तु परोक्षानुभवः आत्मा तु नित्य अपरोक्षः अतः एव अत्र उक्तम् अप्रतिबन्धेन अव्यवधानम् अप्रतिबन्धेन इत्युक्ते विघ्नरहितं प्रतिबन्धः अविद्यमानः प्रतिबन्धः
प्रतिबन्धः नास्ति, विघ्नरहितम्। अव्यवधानम्, अव्यवधानम् इत्युक्ते अन्तरायरहितं, नो स्पेस नो गैप, अव्यवधानम् इत्युक्ते यथा हस्ते फलम् अस्ति, तत् फलं स्पष्टं दृश्यते, तथा एव आत्मा अहम् अस्मि इति साक्षात् अनुभवः अनुभूयते। तेन किं भवति? तस्मिन् समये द्वैतस्य वेदादि आकाशस्य आकाशादि प्रपञ्चस्य समूलं विनाशः भवति। यः साक्षात् कुरुते प्रबोधसमये स्वात्मानम् एव अद्वयम् अहम् आत्मा अद्वयं ब्रह्म इति यदा ज्ञानं भवति, तत्र वेदादि जगत् अध्यस्त जगत् समूलम् अज्ञानेन सह विनश्यति। अत्र श्रुतिप्रमाणमपि आचार्यः व्याख्यानकारः ददाति। यत्र तु सत्यस्य सर्वं तत् आत्मा एव भूत् केन कं पश्येत् इत्यादि श्रुतेः। यत्र तु सर्वम् आत्मा एव अभूत् इति बृहदारण्यक श्रुतिवाक्यम्। यदा सर्वम् आत्मा आत्ममयम् आत्मा भवति, यत् ब्रह्म भवति, तदा द्रष्टा दृश्यं दर्शनम् इति यः त्रिपुटिभेदः अस्ति पूर्वं, तस्य नाशः। द्रष्टा अपि ब्रह्म, दृश्यमपि ब्रह्म, दर्शनमपि ब्रह्म। अतः एव उक्तम्, अतः एव गीतायामपि उक्तं ब्रह्मार्पणं ब्रह्महविः, ब्रह्माग्नौ ब्रह्मणाहुतं, ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना, सर्वं ब्रह्म एव। यानि कारकाणि वर्तन्ते सर्वाणि कारकाणि ब्रह्म एव इत्युक्ते तत्र यः भेदः कल्पितः, कारकादि भेदः पूर्वं द्वैतप्रपञ्चे, सर्वेषाम् उपमर्दनं ज्ञानकाले। अतः द्रष्टा दृश्यं दर्शनमिति त्रिपुटिभेदः न भवति। भक्ति पक्वभक्त्यवस्थायामपि भक्तः भगवान् भक्तिः इति त्रिपुटिभेदः न भवति। तद्वत् ज्ञानभक्त्योः कोऽपि भेदः नास्ति। यदा भक्तिः यदा भक्तिः भक्तः परिपक्वः भवति, भक्तिः परिपक्वः भवति, तत्तु ज्ञानमेव। स्वस्वरूपानुसन्धानं भक्तिः इति अभिधीयते इति आचार्येण विवेकचूडामण्यमपि उक्तम्। स्वस्वरूपानुसन्धानम् एव भक्तिः, पराभक्तिः, तदेव पराभक्तिः। यः भगवान् पूर्वं मया पूजितं सः अहमेव सोऽहं, तदेव पराभक्तिः। ज्ञानी तु आत्मैव मे मतम्। अतः अस्याम् अवस्थायां प्रबोधसमये अस्याम् अवस्थायां भेदः नास्ति। अतः उच्यते केन किं पश्येत् इत्युक्ते तत्र द्वैतं नास्ति, द्वितीयवस्तु नास्ति, केवलम् अद्वैत ब्रह्म एव। तस्मै उक्तरूपाय श्री दक्षिणामूर्तये दक्षिणा गुरुस्वरूपस्य श्रीगुरुः साक्षात्कृत ब्रह्मतत्त्वतया, साक्षात्कृतम् इत्युक्ते ब्रह्मणः अपरोक्षानुभूतिः। साक्षात्कृत ब्रह्मतत्त्वं, साक्षात्कृतं ब्रह्मतत्त्वं येन सह साक्षात्कृत ब्रह्मतत्त्वः इति बहुव्रीहि समासः। तस्य भावः साक्षात्कृत ब्रह्मतत्त्वतया।
साक्षात्कृत ब्रह्म येन ब्रह्मतत्त्वस्य साक्षात्कृतं कृतं सः एव गुरुः, सः एव गुरुः, तस्मै नमः। तादृशः गुरुः त्रिविध परिच्छेद शून्यः भवति। त्रिभिः परिच्छेदैः परिच्छेदैः जगति जगतः पदार्थः त्रिभिः परिच्छेदैः भवन्ति। तत्परिच्छेदः नास्ति, त्रिविध परिच्छेद शून्यः भवति गुरुः। इत्युक्ते द्वैतं नास्ति, त्रिविध परिच्छेदः, परिच्छेद शून्यः गुरुः। देश चेते इति पृच्छेत्। परिच्छेदाः त्रिविधाः भवन्ति। चेते देशपरिच्छेदः, कालपरिच्छेदः, वस्तुपरिच्छेदः। देशपरिच्छेदः इत्युक्ते अत्र एकं वस्तु अस्ति, अन्यत्र तत् नास्ति, अतः तद्वस्तु देशेन परिच्छेदः भवति। तद्वदेव अधुना एतत् वस्तु अस्ति, किन्तु पूर्वं न आसीत्। इत्युक्ते इदानीमेव अस्ति, पूर्वं नासीत्। कालपरिच्छेदः भविष्यति अपि न भवति, भवति वा न भवति। अतः कालेन परिच्छेदः, कालपरिच्छेदः। वस्तुपरिच्छेदः, अत्र पुस्तकम् अस्ति, घटः अस्ति, पुस्तकं घटः न भवति, घटः पटः न भवति, अतः वस्तुना परिच्छेदः इति त्रिविध परिच्छेदाः लोके दृश्यते। गुरुः त्रिविध परिच्छेद शून्यः, गुरुः ब्रह्मस्वरूपः, एतैः भेदैः रहितः इत्यर्थः। त्रिविध परिच्छेद शून्यः, देशकाल वस्तु कृत भेदैः रहितः इत्यर्थः। इत्युक्ते सः अनन्तः, सत्यं ज्ञानम् अनन्तम्। त्रयः प्रकाराः परिच्छेदाः नास्ति, परिच्छेद शून्यः, त्रिविध परिच्छेद शून्यः। अतः त्रिविध परिच्छेद शून्यः सः कथं मनुष्यः भवति? सः ज्ञानोपदिष्टा पुरुषः, ज्ञानस्य उपदिष्ट, सः गुरुः, उपदेशकः इति दक्षिणामूर्तिः। अतः यः गुरुः सः दक्षिणामूर्तिः। दक्षिणामूर्ति दिक् संबंधी दक्षिणा दिक् अभिमुखा मूर्तिः यस्य सः दक्षिणामूर्तिः। भगवान शिवः एव वटवृक्षस्य अधः स्थित्वा उत्तराभिमुखः स्थित्वा दक्षिणाभिमुखेभ्यः ऋषिभ्यः ज्ञानं दत्तवान्, अतः सः दक्षिणामूर्तिः। शिष्याः उत्तराभिमुखाः स्थितवान्, दक्षिणामूर्ति दक्षिण दिक् अभिमुखी कृत्वा उपदेशं दत्तवान्। दक्षिणा इति अस्माभिः पूर्वं दृष्टं। दक्षिणा इति अस्य पदस्य अर्थः चातुर्यं, कुशलता, निपुणता इति। दक्षिण समर्थः इत्युक्ते या मूर्तिः शिष्याणाम् अज्ञानं निवर्तयितुं समर्थः अस्ति, कुशला अस्ति, सा दक्षिणामूर्तिः, सा दक्षिणामूर्तिः। यः साक्षात् परब्रह्म स्वरूपः अस्ति, यः देशकाल वस्तु अपरिच्छिन्नः अस्ति, यः ज्ञानस्य उपदेशकर्ता, सः पुरुषः इति पदस्यापि पूर्णत्वात् पुरुषः, परमात्मा इत्यर्थः। पुरुषः इति पूज्यस्वामिनः महावाक्यं, पुरुषः। सः ज्ञानस्य दाता, सः गुरुः, सः दक्षिणामूर्तिः एव श्रीगुरुमूर्तये। गुरुमूर्ति श्रीयुक्तः यः गुरुः, तस्मै मूर्तये, स्वरूपाय, तादृशाय श्रीगुरुस्वरूपिणे दक्षिणामूर्तये नमः इति
नमस्कारः। श्रीगुरुः साक्षात्कृतं ब्रह्मतत्त्वं येन सः ब्रह्मज्ञानी अस्ति सः एव मम गुरुः तस्मै नमः नमस्कारः। श्रीयुक्तः च असौ गुरुः श्रीगुरुः तस्य मूर्तिः विग्रहः दक्षिणामूर्तिः दक्षिण दिक् अभिमुखा यस्याः सा इति तन्मूर्तये तद्रूपेण अवस्थिताय नमः। तद्रूपेण अवस्थिताय गुरुस्वरूपेण भासमानाय नमः। श्री गुरुमूर्तये दक्षिणामूर्ति नाम्ने परमात्मने नमः। श्री दक्षिणामूर्तये दक्षिणदिक् अभिमुखा मूर्तिः मूर्तिः इत्युक्ते विग्रहः मूर्तिः यस्य तस्मै तस्मै नमस्कारः तन्मूर्तये तद्रूपेण अवस्थिताय ज्ञानोपदिष्ट पुरुषः एव गुरुमूर्तिः दक्षिणामूर्तिः गुरुः सः एव दक्षिणामूर्तिः तस्मै नमस्कारः। अत्र अभेदत्वं प्रदर्शितम् अस्ति। ज्ञानी तु आत्मैव मे मतम् यत् उक्तं गीतायां ज्ञानी तु आत्मैव भगवान् वदति गीतायां तत्र अहं ज्ञानी तु अहमेव इत्युक्ते भेदः नास्ति। यः कृष्णः यः ज्ञानी सः एव कृष्णः। अतः यः प्रबोधसमये साक्षात्कृते यः पुरुषः सः गुरुः एव सः गुरुः दक्षिणामूर्तिः एव इति अभेदत्वं प्रदर्शितं भवति। अनन्तरम् अत्र व्याख्याकारेण दक्षिणामूर्ति इति पदस्य अर्थः श्लोकरूपेण व्याख्याकारः वदति। तत्तु आगामिकक्षायां पश्यामः। एकपृष्ठमेव अस्ति, आगामिकक्षायां पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः। धन्यवादः जी।